नमस्कार, स्वागतम अत्र भवताम सर्वेषाम अस्मिन् संस्कृत वार्ता प्रसारणे। अहम अस्मि चंद्रभूषण झा, संप्रति अद्यतन वार्ता। सीमांध्र प्रदेशे भाजपा टीडीपी दलयोर मध्ये नैर्वाचनिकी संयुति आयत्यामपि प्रवर्तिष्यते। दलद्वयस्य मतभेदाः शुक्रवासरे अपाकृताः। तेलुगु देशम पार्टीति दलाध्यक्षेन चंद्रबाबू नायडू महाभागेन साकं सुदीर्घ मंत्रणानन्तरं भाजपेति दलस्य राष्ट्रीय प्रवक्ता श्री प्रकाश जावडेकर उदघोषयत् यत् तयोः संयुतिः प्रवर्तिष्यते। भाजपा दलं विधानसभायां पूर्वं अस्मै आवंटितं एकं स्थानं परित्यक्ष्यति। प्रत्युत्तरे टीडीपी दलं विधान परिषदि भाजपा दलाय स्थानत्रयं प्रदास्यति। निर्वाचनायोगः एषु दिनेषु राजनीतिक दलानां कट्वालोचनानां भाजनी भूतः। पूर्वं ममता बनर्जी महाभागा अमुम आलोचितवती, इदानीं समाजवादी पार्टीति दलस्य नेतारः अमुम प्रचंडतया आलोचयन्ति। तैः प्रतिपाद्यते यद् भाजपा दलस्य अमित शाहाय क्षमादानं, अपरतः अदसीय नेत्रे आजम खानाय नैर्वाचनिक प्रचार प्रतिबंधः खलु निर्वाचनायोगस्य पक्षपातपूर्णः निर्णयो वर्तते। निर्वाचनायोगस्य स्रोतोभिर् निगदितं यत् शाहेन क्षमा याचना कृता, परञ्च आजम खानेन नाधुनावधि एवं आचरितम्। श्री नरेन्द्र मोदिनः नामक ग्रहणं विनैव कांग्रेस दलाध्यक्षा श्रीमती सोनिया गांधी यः न्यगादीत् यल् लोकतंत्रं कस्यचित् एकस्यैव जनस्य हस्ते सुरक्षितं हस्तातुं नैव अर्हति। तया समाक्षिप्तं यद् भाजपा दलं शासनासन्धिकाम् आरोढुं सर्वानपि सीमानः अतिक्रामते। श्रीमती गांधी छत्तीसगढ़ राज्यस्य सरगुजा लोकसभा संसदीय क्षेत्रे भटगांव स्थले एकां जनसभां संबोधयति स्म। उत्तर प्रदेशस्य मुख्यमंत्री श्री अखिलेश यादवः गतदिने आशास्तवान् यत् समाजवादी पार्टीति दलस्य नेता आजम खानः शीघ्रमेव लोकसभा निर्वाचनेभ्यः नैर्वाचनिक प्रचारं प्रारप्स्यते। निर्वाचनायोगेन अस्य मासस्य एकादशे अहनि आजम खाने अमित शाहे च नैर्वाचनिक प्रचारार्थं प्रतिबंधः प्रवर्तितः आसीत्। कांग्रेस दलस्य नेता श्री अभिषेक मनु सिंघवी यः अभासत यत् समाजवादी पार्टीति नेता आजम खानः भारतीय जनता पार्टीति नेता अमित शाहश्च उभावपि एकस्यैव पणस्य रूपद्वयम् एव वर्तते। असौ लखनऊ नगरे वार्ताहरान् संबोधयन् प्रत्यपादयत् यत् कांग्रेस दलं धर्मनिरपेक्षता नीतौ विश्वसिति। निर्वाचनायोगेन समाजवादी पार्टीति दलाध्यक्षाय श्री मुलायम सिंह यादवाय आदर्शाचार संहितायाः उल्लंघनार्थं सूचना प्रसारिता। एवं आरोपितं यत् श्री यादवः अस्य मासस्य तृतीये दिवसे बुलंदशहर नगरे एकस्यां जनसभायां प्रशासनस्य शिक्षामित्र शिक्षकान् तर्जितवान् यत् ते समाजवादी पार्टीति दलाय मतदानं नैव कुर्वन्ति चेत् तेषां पक्षे गृहीतो निर्णयः परावर्तिष्यते। संचार माध्यमं संबोधयद्भ्यां भाजपा टीडीपी दलाभ्यां स्पष्टीकृतं यत् संयुति विषये उभयोर दलयोर मध्ये न कश्चन भेदो विद्यते, अपि च सर्वाः अपि समस्याः मैत्रीपूर्णरीत्या समाहिताः। प्रधानमन्त्रिणः कार्यालयेन ते आरोपाः निराकृताः येषु प्रोक्तम् आसीत् यत् डॉक्टर मनमोहन सिंहः एकः निष्प्रभावी प्रधानमन्त्री वर्तते। अनेन स्पष्टीकृतं यदि नाम प्रधानमंत्री निष्प्रभावी अभविष्यत् तर्हि विगते दश वर्षावधौ या अभूतपूर्वा प्रगतिः अधिगता सा असंभाव्या एव अभविष्यत्। नवदिल्ल्यां वार्ताहरैः साकं भाषमानः प्रधानमन्त्रिणः संचार परामर्शदः श्री पंकज पचौरी व्यज्ञापयत् यत् प्रधानमन्त्रिणा डॉक्टर मनमोहन सिंहेन प्रायेण द्वादशशत संख्याकानि भाषणानि व्याहृतानि। रिलायंस इति उद्योग प्रतिष्ठानेन मार्च मासस्य एकत्रिंशे दिवसे पूर्णतां गते चतुर्थे त्रैमासिकावधौ स्वीये कुललाभे सुमहदुपचितिः सूचितास्ति। इत्थं संप्रति प्रतिष्ठानस्य कुललाभः एकत्रिंशदुत्तर षड्शताधिक पञ्चसहस्रकोटिरुप्यक मितात्मकः अजायत, यो हि गतवर्षे ऊननवत्यधिक पञ्चशतोत्तर पञ्चसहस्रकोटिरुप्यक मितात्मकः एव अवर्तत। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृत वार्ता प्रसारणम् एतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।
बाय।